ग्राचेत् सर्पशीर्षकरो भवेत् चन्दने भुजगे मन्त्रे प्रोक्षणे पोषणादिषु. If in the pataka the fingers are bent a little, it is called sarpashisha. Sarpashisha hasta viniyogah. Chandane bhujage mantre prokshane poshanadishu devasya udagadaneshu asphale gajakumbhayoho bhujastane tu mallanam yujyate sarpashishakah. मृगशीर्षहस्तः. अस्मिन् अनामिका अङ्गुष्टे प्रसृते मृगशीर्षकः सर्पशीर्षकरस्योर्ध्वे यदा अङ्गुष्ठकनिष्ठिके मृगशीर्षस्तथा हस्तः स तु अधवदनो भवेत्. When the thumb and the little finger in the sarpashisha hand are extended, it becomes mrigashisha. When the thumb and the little finger in the sarpashisha held upwards and when the hands point downwards, it is called mrigashisha. Mrigashisha hasta viniyogah. Streenamartte kapole cha chakramaryadayorapi bhityam vivade nepatye ahme chakrupundrake mrigamukhe rangamalyam पादसंवाहने तथा सर्वस्वे मेलने काममन्दिरे छत्रधारणे सञ्चारे च प्रियाह्वाने युज्यते मृगशीर्षकः. सिंहमुखहस्तः. मध्यमानामिकाग्राभ्याम् अङ्गुष्ठो मिश्रितो यदि शेषौ प्रसारितौ यत्र स सिंहास्याकरो भवेत्. If the middle finger and the ring finger are bent and made to contact the thumb, and if the other two fingers are held straight, it is called simhamukah. Simhamukahasta viniyogah. Home shashe gaje दर्भचलने पद्मदामिनी सिंहानने वैद्यपाके शोधने संप्रयुज्यते.
काङ्गुलहस्तः काङ्गुले अनामिका वक्रा भवेत् ऊर्ध्वा कनीयसी ऊर्ध्वास्त्रेताग्निसंस्थाना तर्जन्यङ्गुष्टमध्यमा। काङ्गुलहस्तविनियोगः लकुचस्य फले बालकिङ्किण्यां घण्टिकार्तके चकोरे क्रमुके बालकुचे कल्हारके तथा चातके नालिकेरे च काङ्गुलो युज्यते करः। अलपद्महस्तः कनिष्ठाध्यावर्तिताश्च विरलास्यो अलपद्मकः। अलपद्महस्तविनियोगः विकचाब्जि कपित्तादिफले आवर्तके कुचे विरहे मुकुरे पूर्णचन्द्रे सौन्दर्यभावने धम्मिल्ले चन्द्रशालायां ग्रामे च ऊद्धृतकोपयोः तटाके शकटे चक्रवाके कलकलारवे श्लाघने सो अलपद्मश्च कीर्तितो भरतागमे। चतुरहस्तः तर्जन्याध्या तत्र श्लिष्टाः कनिष्ठा प्रसृता यदि अङ्गुष्ठो अनामिका मूले तिर्यक् चेत् चतुरकरः। When the index finger, middle finger and the ring finger are held close to each other and bent a little, and the little finger being held straight while the thumb is placed at the front of the ring finger, we have the gesture called chatura. चतुरहस्तविनियोगः कस्तूर्यां किञ्चितार्ते च स्वर्णे ताम्रे च लोहके आर्द्रे खेदे रसास्वादे लोचने वर्णभेदने प्रमाणे सरसे मन्द गमने शकलीकृते आनने धृततैलाधौ युज्यते चतुरकरः।
भ्रमरहस्तः मध्यमाङ्गुष्ठसंयोगे तर्जनी वक्रिताकृतिः शेषा प्रसारिताश्चासौ भ्रमराभिदहस्तकः. When the middle finger and the thumb touch each other, the index is rounded and the other fingers are outstretched. It is called Brahmarahastah or B. Brahmarahasta Viniyogah. Brahmare cha shuke pakshe sarase kokiladishu Brahmarakyascha hastoyam kirtito bharatagame. हंसास्य हस्तः मध्यमाध्यास्त्रयोऽङ्गुल्या प्रसृता विरला यदि तर्जन्यङ्गुष्ठसंश्लेषात् करो हंसास्य को भवेत्. When the middle finger, ring finger and the small finger are separated from each other and are stretched out while the index finger and the thumb touch each other, the hand gesture is called Hamsasya. Hamsasya hasta viniyogah माङ्गल्ये सूत्रबन्धे च उपदेशविनिश्चये रोमाञ्चे मौक्तिकादौ च दीपावर्तिप्रसारणे निकषे मल्लिकादौ च चित्रे तल्लेखने तथा दंशे च जलबन्धे च हंसास्यो युज्यते करः. हंसपक्षहस्तः यदि किञ्चिन्नमं मूलं तर्जन्यादि अङ्गुलित्रयं पताकस्य तदा हस्तः हंसपक्षप्रचक्षते. If the index finger, the middle finger and the ring finger are bent and outstretched in the pataka, then the gesture is called Hamsapakshah. Hamsapakshahasta viniyogah षट्सङ्ख्यायां सेतुबन्धे नखरेकाङ्गने तथा पिधाने हंसपक्षोऽयं कथितो भरतागमे.
सन्दंशहस्त। पुनः पुनः पद्मकोश संश्लिष्टो विरलो यदि सन्दंशाभिधहस्तोऽयं कीर्तितो नृत्यकोविदैः। If the contact between the fingers is broken and is revived again and again in the Padmakosha hasta, it is called Sandamsha, according to the master of dance. Sandamsha hasta vinyogaha. Udhare balidhane cha vrane कीटे महाभये अर्चने पंचसंख्यायां सन्दंशाख्यो नियुज्यते। मुकुलहस्तः अङ्गुलीपञ्चकं चैव मेलायित्वा प्रदर्शने मुकुलाभिधहस्तोऽयम् इत्यते भरतागमे। मुकुलहस्तविनियोगः कुमुदे भोजने पञ्चबाणे मुद्राधिधारणे नाभौ च कदलीपुष्पे युज्यते मुकुलकरः। ताम्रचूडहस्तः मुकुले ताम्रचूडा स्यात् तर्जनी वक्रिता यदि। In the Mukula posture, if the index finger is curved, it is called Tamrachudaha. Tamrachudahasta vinyogaha. कुक्कुटादौ बखे काके उष्ट्रे वत्से चलेखने युज्यते ताम्रचूडाख्य करो भरतवेदिभिः। त्रिशूलहस्तः निकुञ्चनयुत अङ्गुष्टा कनिष्ठास्तु त्रिशूलकः। If the thumb and the little finger are joined together while the other fingers are held straight, it is called Trishulakah. Trishulahasta vinyogaha. Bilvapatre tritvayukte
त्रिशूलकरईरितः। संयुतहस्तः, double hand gestures. अंजलिश्च कपोतश्च कर्कटस्वस्तिकस्थिता डोलाहस्तपुष्पपुटः उत्सङ्गः शिवलिङ्गकः कटकावर्धनश्चैव कर्तरी स्वस्तिकस्तथा शकटं शङ्खचक्रे च सम्पुटः पाशकीलकौ मत्स्यकूर्मो वराहश्च गरुडो नागबन्धकः खट्वा बेरुण्ड इत्येते संख्याताः संयुताकराः। अंजलिहस्तः पताकातलयोर्योगात् अंजलिकरईरितः। When the palms of the hands showing pataka are united, it is called Anjali. Anjalihasta viniyogah. Devata guru viprāṇāṃ namaskareshu anukramat karyashiro mukorastah nribihi pribhiryate-statah kopache parihase cha नास्त्ययं नियम पुनः। कपोतहस्तः कपोतोऽसौ करो यत्र श्लिष्टा आमूलपार्श्वकः। That is kapota when, in Anjali posture, the tips of the fingers and the bottom position of the hands alone are joined together. Kapotahasta viniyogah. Praname guru sambhashe vinaya angikriteshvayam.
कर्कटहस्तः अन्योन्यस्य अन्तरे यत्र अङ्गुल्यो निःसृत्य हस्तयोः अन्तर्बहिर्वा वर्तन्ते कर्कटस्योऽभिधीयते. When the fingers of one hand are clubbed in between the fingers of the other, with the fingers inside or outside, it is called karkatah. Karkatahasta viniyogah samuhagamane tundadarshane shankapurane anganamotane shako namane cha prayujyate. स्वस्तिकहस्तः पताकयोः संनियुक्त करयोर्मणिबन्धयोः संयोगने स्वस्तिकाख्या makare viniyujyate. If the pataka hands are held across each other at the wrist, it is called swastika and it denotes a crocodile. Swastika viniyogah gagane sagaradav cha vistirne samprayujyate. डोलाहस्तः पताकौ ऊरुदेशस्थौ डोलाहस्तो यमिष्यते. When the two pataka hands are placed in line with the thighs, it is called dolahasta. Dolahasta viniyogah नाट्यारम्भे प्रयोक्तव्य इति नाट्यविदो विदुः. पुष्पपुटहस्तः संश्लिष्टाकरयोः सर्पशीर्षपुष्पपुटकरः. In the sarpashisha, if the hands touch each other on one side, they form the pushpaputa gesture. Pushpaputahasta viniyogah नीराजनाविदौ वारिफलादि ग्रहणेऽपि च सन्ध्यायाम् अर्घ्यदानेऽपि मन्त्रपुष्पे च युज्यते.
उत्सङ्गहस्तः अन्योन्यबाहुदेशस्थौ मृगशीर्षशकरौ यदि उत्सङ्गहस्तस्य ज्ञेयः भरतागमवेदिभिः. If the hands gesturing Mrigashirsha are placed on the upper arm of the opposite hand, it is known as Utsanga according to the scholars of Bharata's science. Utsangahasta viniyogah आलिङ्गने च लज्जायाम् अङ्गदादिप्रदर्शने बालानां शिक्षणे चायम् उत्सङ्गो युज्यते करः. शिवलिङ्गहस्तः वामे अर्धचन्द्रो विन्यस्तः शिखरः शिवलिङ्गकः. शिवलिङ्गहस्तविनियोगः विनियोगस्तु तस्यैव शिवलिङ्गस्य दर्शने. कटकावर्तनहस्तः कटकामुखयोपान्योः स्वस्तिको मणिबन्धयोः कटकावर्तनाख्यस्यादिति नाट्यविदो विदुः. कटकाहस्तविनियोगः पट्टाभिषेके पूजायां विवाहादिषु युज्यते.